इत्युवाच। देवदेव महादेव करुणाकर शङ्कर त्वया प्रसादशीलेन कथितानि रमापतेः बहूनामवताराणाम् बहूनि कवचानि च इदानीम् श्रोतुमिच्छामि हयास्य कवचम् विभो। शिव उवाच। देवि प्रियम् वदे तुभ्यम् रहस्यमपि मत्प्रिये कलशाम्बुधिपीयूषम् हयास्य कवचम् वदे। महाकल्पान्तयामिन्याम् सञ्चरम् सुहरिः स्वयम् लीलया हयवक्त्राख्यरूपमास्थाय यो हरत् पुत्रवात्सल्यतो मह्यम् विरिञ्चिरुपदिष्टवान्। हयास्य कवचस्यास्य ऋषिर्ब्रह्मा प्रकीर्तितः।